श्रीशङ्कराचार्याष्टकम्। विश्वस्य यः सकलमङ्गलधारणाय पूर्णातटे विधृत्वान्मनुजावतारं तं पादनम्रजनतापनगजेन्द्रवज्रं श्रीशङ्करं यतीवरं शिरसा नमामि। यस्यास विश्वमिव नन्दकुमारवक्त्रे शास्त्राकरः किमपि बालविशालबुद्धौ प्रज्ञाप्रभास्तिमितपण्डितमण्डलं तं श्रीशङ्करं शिवगुरोस्तनयं नमामि। सञ्चर्ययेन पवनेन यथार्यभूमौ वेदेषु दुष्टरचितापहत्पह्यत्ता च धूलिः तं तार्किकादिमदमत्तगजेन्द्रसिंहं श्रीशङ्करं शिवकरं सततं नमामि। भाष्यत्रयं मतिमलापहरं विरच्य कैवल्यमार्गैव यो निदधौ प्रदीपान् तं सर्वशास्त्रनिगमागमह्यद्जगतज्ञं श्रीशङ्करं भयहरं सदयं नमामि। येन स्वकीययशसा परमोज्ज्वलेन दिग्वारणः समभिषिचकृतः सुशुभ्रः पाखण्डदुष्टमतखण्डलब्धकीर्तिं श्रीशङ्करं सकललोकहितं नमामि। अद्वैततत्त्वममलं श्रुतिसम्मतं च येनोपदिष्टमिह जीवशिवैक्यकारी संसारदुस्तरसमुद्रमहातरं तं श्रीशङ्करं विनतकल्पतरुं नमामि। काश्मीरदेशगतपीठमनन्यभुक्तं श्रीशारदाख्यमधिरुह्यच्च योदिदेश अद्वैततत्त्वमहतिं पुनरेकदातं श्रीशङ्करं निरुपमेयकृतिं नमामि। संस्थाप्य धर्ममपहृत्य परामविद्यां सत्यं प्रकाश्य जनतोपकृतास्ति येन ध्येयार्थमेव कृतभूरि च मत्कृतिं तं श्रीशङ्करं प्रवरयोगिवरं नमामि। पापोऽस्मि मन्दमतिरस्मि तथा नधीतः सत्यं परं त्वमसि शङ्करदीनबन्धुः आलोकयायि शिववत्सलवीक्षितैर्माम् इत्येव दासगणुशिष्यलवस्य कामः इति स्वामिवरदानन्दभारतीकृतं श्रीशङ्कराचार्याष्टकं सम्पूर्णम्।